नमस्कार मित्राणि शुभसन्ध्या। पूर्वं वयं संस्कृतभाषामनोविज्ञानं पुनश्च संस्कृतशिक्षणपद्धतीनां सम्पर्के अनेकाः अनेकान् प्रश्नान् वयम् आलोचितवन्तः। अद्यापि वयं तद्वदेव केचन नूतनान् प्रश्नान् अत्र वयं प्रस्तुतं कुर्मः। पश्यामः एव ये खलु नूतनाः सन्ति ते तु अत्र इन्स्टाग्राम् मध्ये फलो कर्तुं शक्नुवन्ति। इतः भवन्तः संस्कृतशिक्षकनियुक्तिसम्पर्कीयसूचनाः प्राप्तुमपि शक्नुवन्ति एव। CHT OSHT इत्यादि परीक्षार्थं यत्किमपि PDF आदिकं भवति तत्सर्वं भवन्तः टेलिग्राम् तः अपि प्राप्तुमपि अर्हन्ति एव। आगच्छन्तु प्रथमं प्रश्नं पश्यामः। प्रथमः प्रश्नः अस्ति, कुत्र शब्दविदः शब्द अर्थयोः अभेदं सम्बन्धं स्वीकुर्वन्ति? कुत्र शब्दविदः एकवारं प्रश्नम् अवगच्छन्तु। शब्दविदः शब्द अर्थयोः अभेद इत्युक्ते प्रभेद इत्यादि विषये सम्बन्धं स्वीकुर्वन्ति। अर्थविज्ञाने, पदविज्ञाने, वाक्यविज्ञाने, ध्वनिविज्ञाने। कस्मिन् विज्ञाने शब्दस्य अर्थविषये अधिकचर्चा भवति इति अत्र प्रश्नं करोति। अर्थविज्ञाने अथवा पदविज्ञाने अथवा वाक्यविज्ञाने अथवा ध्वनिविज्ञाने। अत्र पश्यामः चेत् समीचीन उत्तरं भवति अर्थविज्ञाने इति। अत्र शब्दमेव पश्यन्तु, शब्दस्य अर्थ, शब्द अर्थयोः अभेदं, शब्द पुनश्च अर्थ एतयोः मध्ये प्रभेदविषये कुत्र आगच्छति? अर्थविज्ञाने। यतोहि पदविज्ञाने किं भवति? पदानां निर्माणं कथं करणीयं, पदपदमध्ये कः प्रभेदः इत्यादि विषये चर्चा भवति पदविज्ञाने। एकस्य पदस्य निर्माणं वयं कथं कुर्मः, पदस्य सुन्दरतां कुतः आगच्छति, सौन्दर्यता कुतः आगच्छति, एतेषु विषयेषु एव तत्र पदविज्ञाने चर्चा भवति। परवर्ती समये अस्ति वाक्यविज्ञाने। वाक्यविज्ञानं किं भवति? वाक्यानां रचना कथं करणीया, विशेष्य विशेषणस्य प्रयोगः कथं करणीयं, सर्वनामानां प्रयोगः कथं करणीयम्, एतेषु विषयेषु वाक्यविज्ञाने चर्चा भवति। तद्वदेव ध्वनिविज्ञाने शब्दानाम् उच्चारण, शब्दानां प्रयोग इत्यादि विषये चर्चा भवति। अतः शब्दविद शब्द अर्थयोः अभेदं कुत्र चर्चा भवति इत्युक्ते अर्थविज्ञाने इति। अतः सम्यक् विकल्पः प्रथमः एव। सम्प्रति परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नः भवति, लौकिकसंस्कृतं कस्मात् विकसितं? संस्कृतं तु वयं जानीमः, संस्कृतं एकं भवति वैदिकसंस्कृतम्, अन्यमेकं भवति लौकिकसंस्कृतम् इति। वैदिकसंस्कृतम् इत्युक्ते वैदिकयुगे यत् संस्कृतं प्रचलितम् आसीत् तदेव उच्यते वैदिकसंस्कृतम् इति। तद्वदेव लौकिकसंस्कृतम् इत्युक्ते किम्? इत्युक्ते लोकैः प्रचलितं संस्कृतम्, अर्थात् समाजे यत् संस्कृतं प्रचलति तदेव भवति लौकिकसंस्कृतम् इति। लौकिकसंस्कृतं कस्मात् संस्कृतात् विकसितम् इति अत्र प्रश्नं करोति एव। अत्र विकल्पाः सन्ति, पश्यन्तु एकवारं। ग्रीक् भाषातः, पालीभाषायाः, वैदिकसंस्कृतात्, प्राकृतभाषातः। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। लौकिकसंस्कृतं कस्मात् विकसितम्? अत्र पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति वैदिकसंस्कृतात् इति। प्रारम्भिकक्षेत्रे वैदिकसंस्कृतमेव प्रचलितम् आसीत्। वैदिकयुगे यज्ञ होम इत्यादि कार्येषु अधिकाधिकवैदिकसंस्कृतस्य प्रयोगः आसीत्। परवर्ती समये वैदिकसंस्कृतस्य स्थाने लौकिकसंस्कृतस्य आगमनम् अभवत्। इत्युक्ते लोकानां व्यवहारयुक्त यत् संस्कृतं, सरलसंस्कृतं तदेव उच्यते लौकिकसंस्कृतं। लौकिकसंस्कृतस्य प्रथम आदिग्रन्थः किम् इति कदाचित् प्रश्नः अपि भवति। प्रथमं लौकिकसंस्कृतकाव्यं किं? तत्र रामायणमेव भवति अस्माकं लौकिकसंस्कृतस्य प्रथमं काव्यं, यस्य रचनाकारः भवति वाल्मीकिः इति। वैदिकसंस्कृतस्य प्रथम कृति किं इत्युक्ते ऋग्वेदः। अस्तु, लौकिकसंस्कृतं कस्मात् विकसितम् इत्युक्ते वैदिकसंस्कृतात्। वैदिकात् लौकिकम् आगच्छति, लौकिकात् परं पाली, प्राकृत अपभ्रंश, परवर्ती समये अन्यभाषाः भारते नाम उत्पन्नाः भवन्ति। परवर्ती प्रश्नं प्रति गच्छामः। तृतीयं प्रश्नं पश्यामः। अत्र तृतीयप्रश्नः भवति, कुत्र स्वरयन्त्रस्य मुखस्य च उपयोगात् परिश्रमः अधिकः भवति? लेखने, सस्वरपठने, श्रवणे, मौनपठने। कुत्र स्वरयन्त्रस्य मुखस्य च उपयोगात् परिश्रमः अधिकः भवति? पश्यन्तु, स्वरयन्त्र इत्युक्ते मुखस्य पूर्णकार्यम् अत्र प्रचलति, अतः मुखम् इति वदति। मुखस्य पुनश्च स्वरयन्त्र इत्युक्ते, स्वरयन्त्र इत्युक्ते कण्ठ, तालु, एते सर्वे एतेषां कार्यं कुत्र अधिकरूपेण प्रचलति? लेखने तु केवलं हस्तस्य अधिकं कार्यं प्रचलति, पुनश्च श्रवणे तु कर्णस्य कार्यं प्रचलति। मौनपठने यद्यपि प्रचलति तथापि तथा न प्रचलति। अतः अत्र सम्यक् उत्तरं किं भवति? सस्वरपठने इति। सस्वरपठने किं भवति? स्वरयन्त्रस्य मुखस्य च अधिकं कार्यं चलति। यदा स्वरेण वयं पठामः तदा स्वरयन्त्रस्य कार्यम् अधिकरूपेण चलति। कदाचित् मौनपठने किं भवति? सर्वेषां तन्त्रीणां कार्यं सम्यक् रूपेण न चलति। मौनम् अस्ति, अतः
स मनसि एव पठति, अतः तत्र मुखस्य कार्यं तथा न चलति, अतः सम्यक् विकल्पः अत्र सस्वरपठनम् इति एव भवति। परवर्ती प्रश्नं पश्यन्तु, विद्यालयपत्रिका छात्राणां किं वर्धयति? विद्यालयपत्रिका द्वारा, विद्यालयपत्रिका इत्युक्ते मेगजिन्, विद्यालयपक्षतः यत् मेगजिन् आगच्छति तेन छात्राणां कस्मिन् क्षेत्रे वृद्धिः भवति? पठनकौशलस्य, भाषणकौशलस्य, लेखनकौशलस्य, श्रवणकौशलस्य। समीचीनम् उत्तरम् अत्र किं भवितुमर्हति? भवन्तः वक्तुं शक्नुवन्ति एव। विद्यालयपत्रिका द्वारा छात्राणां लेखनकौशलस्य वृद्धिः भवति। लेखनकौशलं भवति अस्माकं रचनात्मककौशलं, रचनात्मककौशलं यतोहि पत्रिका मध्ये वयं लिखित्वा एव स्थापयामः, न तु पठामः पत्रिका द्वारा, न तु शृण्मः, न हि वयं भाषणं कुर्मः। अतः विद्यालयपत्रिका द्वारा छात्राणां लेखनकौशलस्य वृद्धिः भवति एव। अतः सर्जनात्मक रचनात्मककौशलस्य छात्राणां वृद्धिः भवति, अतः सम्यक् विकल्पः अत्र भवति लेखनकौशलद्वारा, नाम विद्यालयपत्रिका द्वारा छात्राणां लेखनकौशलस्य विकासं भवति। ये लिखन्ति तेषामेव भवति, यद् ये न लिखित्वा केवलं पठन्ति तेषां कृते पठनकौशलस्य वृद्धिः भवति, किन्तु विद्यालयपत्रिकायाः लक्ष्यं भवति एव छात्राणां लेखनकौशलस्य विकासः इति। कस्यां पद्धत्यां शब्दसौन्दर्यस्य अर्थचमत्कारस्य रसानुभूतेश्च स्थानं नास्ति? एतेषु कुत्र शब्दसौन्दर्यं, अर्थचमत्कार, रसानुभूति एतेषां स्थानं नास्ति? पाठ्यपुस्तकपद्धत्यां, अन्वयपद्धत्यां, व्याकरण अनुवादपद्धत्यां, प्रत्यक्षपद्धत्यां। कस्यां पद्धत्यां किं भवति इत्युक्ते नाम शब्दसौन्दर्यस्य पुनश्च अर्थयः, चमत्कारिता, रसानुभूतिप्राप्तिः एतत् सर्वं प्राप्तिः न भवति। कस्यां पद्धत्यां? पश्यन्तु अत्र प्रत्यक्षपद्धतिः अस्ति, प्रत्यक्षपद्धत्यां शब्दस्य महत्त्वं वयं जानीमः, संस्कृते एकः विषयः अस्ति, संस्कृतेन तस्य विशेषस्य अर्थं वयं जानीमः, अतः अत्र तु प्रत्यक्षपद्धतिः शुद्धमस्ति एव। नाम अत्र तु किं शब्दसौन्दर्यम्, अर्थचमत्कार, रसानुभूति इत्यादीनां तु अत्र महत्त्वं भवति एव। तद्वदेव पाठ्यपुस्तकमध्ये यथा अस्ति तद्वदेव पाठनीयम् अत्र। अतः पाठ्यपुस्तकपद्धत्यामपि अस्ति, अन्वयपद्धत्यां तु वयं रसानुभूतिं प्राप्नुमः, अतः एतदपि न भवति। किन्तु व्याकरण अनुवादपद्धत्यां किं भवति? वयम् अत्र अर्थस्य किं कुर्मः? अनुवादं कृत्वा पठामः, अतः अत्र किं भवति? शब्दस्य सौन्दर्यस्य नष्टं भवति, अर्थस्य चमत्कारितायाः नष्टं भवति, रसानुभूतिः अपि प्राप्तिः न भवति। अतः अत्र सम्यक् विकल्पः भवति व्याकरण अनुवादपद्धतिः इति। परवर्ती प्रश्नं, षष्ठप्रश्नं प्रति गच्छामः, पश्यामः। खण्डान्वयपद्धत्यां विशेषणानां ज्ञानाय कीदृशः प्रश्नः समीचीनः अस्ति? अन्वयपद्धतीनां सम्पर्के तु भवन्तः जानन्ति एव, अन्वयपद्धतिः द्विविधम् अस्ति, एकम् अस्ति खण्डान्वय, अन्यम् एकम् अस्ति दण्डान्वय। दण्डान्वय मध्ये सम्पूर्णं वाक्यं गद्यरूपेण लेखनीयं, खण्डान्वय मध्ये प्रश्नरूपेण भवेत्। अतः अत्र प्रश्नं करोति, खण्डान्वयपद्धतिः तु प्रश्नयुक्तम् अस्ति, किन्तु तत्र विशेषणपदस्य ज्ञानार्थं कीदृशः प्रश्नः समीचीनः भवति? अत्र किम् अस्ति पश्यन्तु, प्रथमविकल्पः अस्ति कः हसति। कः हसति इति दृष्टवन्तः, किं ज्ञातवन्तः? अत्र कर्तृपदस्य आवश्यकता अस्ति, अतः कः हसति इति अशुद्धं भवति। कुत्र हसति? अत्र कुत्र हसति इत्युक्ते सप्तमीविभक्तियुक्तपदम् अत्र पृच्छति एव, अतः अयं विकल्पः अपि न भवति। किं करोति? अत्र कर्मपदं पृच्छति। अन्तिमविकल्पं पश्यन्तु, कीदृशः बालकः। अत्र अस्ति कीदृशः बालकः। कीदृशः बालकः इति शब्दं दृष्ट्वा वयं किं ज्ञातवन्तः? यत् अत्र बालकस्य विशेषणम् अत्र आगन्तुम् अर्हति। सुन्दरः बालकः अथवा सुन्दरबालकः अथवा असमीचीनबालकः, स्थूलः बालकः, एतत् सर्वं किम् अस्ति? विशेष्यपदं भवति बालकः, तस्य विशेषणरूपं भवति। अतः अत्र सम्यक् विकल्पः चतुर्थविकल्पे भवति। कीदृशः बालकः विशेषणपदस्य ज्ञानार्थम् आवश्यकं भवति एव। परवर्ती सप्तमप्रश्नं प्रति गच्छामः। सप्तमप्रश्नः अस्ति, कदा गद्यशिक्षणं समीचीनं भवेत्? गद्यशिक्षणं कदा सम्यक् भवति? अत्र पश्यन्तु किम् अस्ति? वाक्यशिक्षणविधानां परित्यज्य अन्वितिशिक्षणविधानां स्वीक्रियते चेत्, इत्युक्ते वाक्यशिक्षणं वयं त्यजामः, अत्र वाक्यं विधिं न पाठयामः, केवलम् अन्वितिविधिं यदि पाठयामः तेन गद्यशिक्षणं सम्यक् भवति वा? अन्वितिशिक्षणविधीनां परित्यज्य वाक्यशिक्षणविधीनां स्वीक्रियते चेत्, अन्विति इत्युक्ते, अन्विति इति शब्दस्य अर्थम् एकवारम् अवगच्छन्तु। अन्विति इति शब्दस्य अर्थं भवति कष्टात् सरलं प्रति। कश्चन विषयः कष्टयुक्तम् अस्ति, तमेव विषयं यदि सरलरूपेण वयं लिखामः तदेव उच्यते अन्विति इति। अन्वितिशिक्षणद्वारा पाठयामः चेत् लाभः, अथवा अन्वितिशिक्षणं परित्यजामः चेत् लाभः। एकैकं वाक्यं स्वीकृत्य बोधयेत् चेत् अयं तु कदापि न सम्यक्। एकमेकं वाक्यं यदि बोधयामः तत् बहुकालः गच्छति। वाक्यशिक्षणविधानेन बोधयेत् चेत्, वाक्यशिक्षण यथा वाक्यस्य रचना इत्यादि भवति, तेन शिक्षा दद्मः चेत् लाभः अस्ति। पश्यामः चेत् अत्र सम्यक् विकल्पः अस्ति। प्रथमविकल्पः एव
अन्वितिशिक्षणविधानं स्वीकुर्मः चेत् यदि अन्वितिरूपेण यदि वयं पाठयामः सरलसंस्कृतेन तस्य कष्टशब्दानां भिन्नभिन्नविभागं कृत्वा पाठयामः चेत् बहु लाभदायकः भवति एव। परवर्ती प्रश्नः अस्ति खण्डान्वयपद्धत्यां प्रश्नाः कीदृशाः भवन्ति। खण्डान्वयपद्धतिं तु भवन्तः जानन्ति। खण्डान्वयपद्धत्यां ये प्रश्नाः सन्ति ते प्रश्नाः कीदृशाः भवन्ति। व्याकरण आधारितः, साहित्य आधारितः, विश्लेषणात्मकः, उपयुक्तेषु किमपि न। अत्र ये केपि अस्माकं के प्रश्नाः सन्ति नाम खण्डान्वयपद्धत्यां ये खलु प्रश्नाः सन्ति ते प्रश्नाः कीदृशाः प्रश्नाः सन्ति इति प्रश्नम् अत्र करोति। व्याकरण आधारितः, साहित्य आधारितः, उपयुक्तेषु किमपि न अथवा विश्लेषणात्मकः। सम्यक् विकल्पः किं भवितुमर्हति भवन्तः वक्तुं शक्नुवन्ति एव। अत्र अनेन दण्डान्वयपद्धतिद्वारा यदि वयं पठामः तत्र किं भवति व्याकरणज्ञानप्राप्तिः भवति। किन्तु अत्र साहित्य आधारितप्रश्नः आगच्छति। अत्र सम्यक् विकल्पः भवति साहित्य आधारितप्रश्नाः भवन्ति। यथा उदाहरणमेकं वदामि। अत्र प्रश्नः अस्ति विद्या ददाति विनयम् इति एकं सुभाषितं प्रसिद्धमस्ति। विद्या ददाति विनयं विनयात् याति पात्रता। अत्र प्रश्नम् आगच्छति विद्या किं ददाति, अत्र प्रश्नः विनयं ददाति। अत्र व्याकरणसम्पर्कितप्रश्नस्य प्रश्नमेव न आगच्छति। अतः सम्यक् भवति साहित्य आधारित इति। परवर्ती अस्ति परीक्षाः केवलं प्रमाणपत्रस्वीकरणाय मुख्यमेव न तु ज्ञानार्जनाय। तद्वदेव अस्ति परीक्षा केवलं प्रमाणपत्रस्वीकरणाय मुख्यमेव ज्ञानार्जनाविषये तु गौणम् एव। कीदृशी परीक्षा मौखिकप्रश्नयुक्ताः, वस्तुनिष्ठप्रश्नयुक्ताः, निबन्धरूपप्रश्नयुक्ताः एतेषु किमपि न। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति न यदि सर्वे प्रश्नाः निबन्धरूपाः भवन्ति तत्र किं भवति केवलं प्रमाणपत्रप्राप्तिनिमित्तं तादृशी परीक्षा भवति। किन्तु ज्ञानार्जनाय तादृशी परीक्षा न प्रचलति। यथा भवन्तः द्रष्टुं शक्नुवन्ति प्रथमकक्षातः नवमीकक्षापर्यन्तं या कापि परीक्षा प्रचलति तत्र केवलं कीदृशाः प्रश्नाः अधिकाधिकाः भवन्ति निबन्धयुक्ताः। तेन किं लाभः भवति केवलं छात्राः प्रमाणपत्रं प्राप्तुं शक्नुवन्ति। तेन छात्राणां ज्ञानार्जनस्य आकलनं वयं कर्तुं न शक्नुमः एव। अतः सम्यक् विकल्पः किं भवति निबन्धरूपप्रश्नयुक्ताः इति। परवर्ती प्रश्नं पश्यन्तु कस्मिन् भाषाविज्ञाने भाषायां प्रयुक्तानां सर्वेषां तत्त्वानां पारस्परिके विशिष्टे सन्दर्भे अध्ययनं क्रियते। कीदृशं भाषाविज्ञाने भाषायां प्रयुक्तानां सर्वेषां तत्त्वानां पारस्परिके विशिष्टे सन्दर्भे अध्ययनं क्रियते। प्रायोगिकभाषाविज्ञाने, संरचनात्मकभाषाविज्ञाने, वर्णात्मकभाषाविज्ञाने अथवा तुलनात्मकभाषाविज्ञाने। पश्यामः चेत् अत्र सम्यक् विकल्पः किम् अस्ति संरचनात्मकभाषाविज्ञाने। रचना यत्र अस्ति तत्र भाषायाम् अधिकचर्चा भवति। यत्र रचना न्यूना भवति तत्र भाषायाः महत्त्वं न्यूनं भवति। अतः सम्यक् विकल्पः अत्र संरचनात्मकभाषाविज्ञाने इति सम्यक् विकल्पः भवति एव। द्वितीयविकल्पः संरचनात्मकभाषाविज्ञाने इति। परवर्ती प्रश्नं पश्यन्तु गद्यशिक्षणस्य लक्ष्यमस्ति भाषाज्ञानसम्पादनं किन्तु कविताशिक्षणस्य प्रधानं लक्ष्यं किम्। गद्यशिक्षणस्य लक्ष्यं किम् अस्ति भाषाज्ञानसम्पादनम्। एतत् स्मरणे स्थापयन्तु कदाचित् प्रश्नः भवितुमर्हति गद्यशिक्षणस्य लक्ष्यं किम् अस्ति भाषाज्ञानसम्पादनं। मम यावत् स्मरणम् अस्ति CHT 2022 मध्ये एवं प्रश्नः आसीत् एव गद्यशिक्षणस्य मुख्यं लक्ष्यं किम् आसीत् इति। अहं तद् अशुद्धं कृतवान् अतः मम स्मरणे अस्ति गद्यशिक्षणस्य लक्ष्यं किम् अस्ति भाषाज्ञानसम्पादनं किन्तु पद्य अथवा कविताशिक्षणस्य प्रधानं लक्ष्यं किं तद्भवति रसस्वादानं। रसस्वाद प्राप्तिः एव तस्य भवति पद्यशिक्षणस्य प्रमुखलक्ष्यं। भाषासाहित्यसम्पादनं न, मनसि अभिरुचि उत्पादनं न, भाषासामर्थ्यसम्पादनं न, तस्य मुख्यं लक्ष्यं किम् अस्ति रसस्वादप्राप्तिः इति। परवर्ती प्रश्नं प्रति गच्छामः वाक्यं रसात्मकं काव्यम्। अत्र अधस्तनेषु किं भवति लक्षणम् अनुलक्षणस्य प्रकल्पनं, लक्ष्यम् अनुलक्षणस्य प्रकल्पनम्, एकदेव लक्ष्यम् लक्षणं प्रकल्पनम् अथवा अत्र लक्ष्यलक्षणं नास्ति। समीचीनम् उत्तरम् अत्र किं भवितुमर्हति भवन्तः अपि वक्तुं शक्नुवन्ति एव। वाक्यं रसात्मकं काव्यम् अत्र अधस्तनेषु किं भवति इति प्रश्नं करोति सामान्यरूपेण लक्षणम् अनुलक्ष्यस्य प्रकल्पनम् अथवा लक्ष्यम् अनुलक्षणस्य प्रकल्पनम्। एकवारम् एतत् अवगच्छन्ति चेत् व्याकरणसम्पर्के अस्ति। व्याकरणम् इत्युक्ते अत्र सम्यक् विकल्पः अत्र किं भवति लक्ष्यम् अनुलक्षणस्य प्रकल्पनम् इति। समुचितविकल्पः लक्ष्यम् अनुलक्षणस्य विकल्पनम्। आरोह अवरोह सम्पर्के अस्ति एव स्वतन्त्रं क्षत्रं तदर्थं स्वीकुर्मः एव। परवर्ती प्रश्नः अस्ति खण्डान्वयपद्धत्यां क्रियाणां ज्ञानाय अधस्तनेषु कः प्रश्नः समीचीनः। क्रियापदं ज्ञातुम् एतेषु कः प्रश्नः समीचीनं भवति। कुतः आगच्छति, किमर्थं गच्छति, किं कः करोति, किं करोति, एतेषु समीचीनविकल्पः किम् अस्ति।
खण्डान्वयपद्धति तु प्रश्नोत्तरात्मक अस्ति। अतः एतेषु क्रियापदस्य ज्ञानार्थं कः विकल्पः समीचीनः अस्ति। अत्र पश्यामः चेत् समुचितविकल्पः अत्र किं भवति, क्रियापदस्य ज्ञानार्थं किं करोति नाम पठति, किं करोति नाम पठति। अत्र वाक्यमस्ति एव, बालकः विद्यालये पठति, एवं किमपि वाक्यमस्ति इति चिन्तयन्तु एव। तत्र प्रश्नम् आगच्छति, बालकः किं करोति न बालकः पठति। अतः क्रियापदस्य ज्ञानार्थं सम्यक् किं भवति, किं करोति इति विकल्पः एव अत्र सम्यक् इति परिदर्शयति एव। अन्ये यथा कुतः आगच्छति, पञ्चमविभक्तिज्ञानं भवति, किमर्थं करोति, क्रियायाः कार्यं किम् अस्ति, कर्तृपदस्य कर्तुः कार्यं किम् अस्ति तद् ज्ञातुं किमर्थं करोति इति प्रश्नस्य आवश्यकता। कः करोति, कर्तृपदस्य ज्ञानार्थं। परवर्ती प्रश्नं पश्यन्तु, संस्कृतभाषा अस्ति, संस्कृतभाषा एका कीदृशी भाषा अस्ति, विश्लेषणात्मिका, अन्वेषणात्मिका, संश्लेषणात्मिका, उपयुक्तेषु किमपि न। पश्यामः चेत् अत्र सम्यक् विकल्पः कः भवति इत्युक्ते अत्र संस्कृतभाषा अस्माकं भवति एका संश्लेषणात्मिका भाषा। परवर्ती प्रश्नं पश्यन्तु, सम्पूर्णपाठस्य सारांशः पुनरावृत्ति शब्दार्थ विवेचनं विवेचनम् इति स्थाने विवेचनम् इति अभवत्। विवेचनं च यस्मिन् सोपाने भवति तत् किं भवति, प्रस्तुतीकरणं, सामान्यीकरणं, प्रस्तावना, प्रयोग, अनुप्रयोगः। पश्यामः चेत् अत्र समुचित उत्तरं किं भवति, अत्र पश्यन्तु, प्रस्तावना आरम्भे आगच्छति, प्रयोगः अनुप्रयोगः अन्तिमे भवति एव, प्राक्टिकल् अस्ति एव, प्रस्तुतीकरणम् अपि नाम प्रस्तावनायाः पूर्वं भवति, सिद्धतां करणीयं भवति एव। अतः सम्यक् विकल्पत्र किं भवति, सामान्यीकरणं, सम्पूर्णपाठस्य सारांशं वदामः, तत्र पुनरावृत्तिप्रश्नान् पृच्छामः, शब्दस्य अर्थं वदामः, यस्मिन् सोपाने प्रचलेत् तद् भवति एव सामान्यीकरणम् एव। हर्वटीय पञ्चपद्धतिः किन्तु सामान्यीकरणं भवति एव, एतत् सर्वमेव केवलं प्रस्तावना, अनन्तरं भवति एव सामान्यीकरणम्, अनन्तरम् आगच्छति एव मूल्याङ्कनम् इति, एवं प्रकारेण ते लघु कृतवन्तः। परवर्ती समये 16 प्रश्नम् अस्ति, पश्यन्तु, कदा सम्पूर्णपाठ्यचक्रस्य अध्ययनस्य आवश्यकता नास्ति, कस्मिन् समये सम्पूर्णं पाठ्यक्रमं वयं न पठामः। यदि निबन्धरूपेण सर्वे प्रश्नाः भवन्ति, वस्तुनिष्ठप्रश्नाः सर्वे भवन्ति चेत्, मौखिकप्रश्नाः सर्वे भवन्ति चेत्, उपयुक्तेषु किमपि न। अत्र पश्यन्तु, समुचितविकल्पः अत्र किं भवति, कदा सम्पूर्णपाठ्यक्रमस्य अध्ययनस्य आवश्यकता नास्ति इत्युक्ते यदि सर्वे प्रश्नाः निबन्धयुक्ताः भवन्ति, सर्वे प्रश्नाः यदि निबन्धयुक्ताः भवन्ति, तैः किं भवति, अस्माकं सम्पूर्णपाठ्यस्य पठनस्य आवश्यकता न भवति एव। यथा वयं शिक्षाशास्त्री मध्ये भवतु अथवा अन्य यत्र लिखितनिबन्धपरीक्षा भवति, तत्र वयं किं कुर्मः, यूनिट् अनुसारं पठामः, एतद् यूनिट् पठामः, अन्य यूनिट् त्यजामः। कारणं किम् अस्ति, एतस्मात् सन्दर्भात् एकं दीर्घ उत्तरमूलकप्रश्नम् आगच्छति, तदेव लिखित्वा आगच्छामः इति। अतः यदि सर्वे प्रश्नाः यदि किं भवन्ति नाम निबन्धयुक्तप्रश्नाः भवन्ति, तर्हि सम्पूर्णपाठ्यक्रमस्य पठनस्य एव आवश्यकता नास्ति। परवर्ती प्रश्नं पश्यन्तु, निबन्धरूपप्रश्नाः प्रतिशतम् अङ्कानां कृते परिमिताः इत्युक्ते लाङ्ग् टैप् आफ् क्वश्चिन्, बिग् टैप् आफ् क्वश्चिन्, शार्ट् टैप् आफ् क्वश्चिन् मध्ये कियत् भागं भवेत्। अत्र प्रश्नं करोति, लाङ्ग् टैप् आफ् क्वश्चिन् कियत् प्रतिशतं भवेत् इति, 80, 50, 70, 40। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति, 50 परिमितं। 50% यदि लाङ्ग् टैप् आफ् क्वश्चिन् भवति चेत् अर्धभागमपि किं भवेत्, तत्र शार्ट् टैप् आफ् क्वश्चिन् भवेत्। एवं तत्र परीक्षायाः कश्चित् नियमः अस्ति एव, तद्वदेव भवन्तः द्रष्टुं शक्नुवन्ति। यत्किमपि परीक्षा भवति, विद्यालयस्तरे भवतु अथवा महाविद्यालयस्तरे भवतु, तत्र 50 परिमितम् एव किं भवति, प्रतिशतम् अङ्कानामेव प्रश्नाः तत्र भवन्ति एव। परवर्ती प्रश्नः अस्ति, पश्यन्तु 18 प्रश्नः, शलाका एका मौखिकपरीक्षा। अत्र शलाका कं सूचयति, शलाकः इति शब्दः यदा भवति, सा शलाका इति शब्दः कं सूचयति, लघुकाष्ठखण्डं, गृहं, कलमं, पुस्तकं। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव, शलाका इति शब्दः कं सूचयति इति। अत्र पश्यामः चेत् सम्यक् विकल्पः भवति, लघुकाष्ठखण्डम् इति। एकं शलाका लघुकाष्ठखण्डं सूचयति। एतत् अस्माकं मौखिकपरीक्षा एकः अंशः अस्ति। शलाकापरीक्षा इदानीं केवलं संस्कृतक्षेत्रे एव परिदृश्यते, न तु अन्येषु क्षेत्रेषु। मौखिकपरीक्षायाः अंशः भवति एव शलाकापरीक्षा। अग्रे गच्छामः, परवर्ती प्रश्नं 19 प्रश्नः अस्ति, अधस्तनेषु कः वस्तुनिष्ठपरीक्षायाः दोषः भवति। वस्तुनिष्ठपरीक्षा दोषः एतेषु कः अस्ति, छात्राः परीक्षार्थं सन्नद्धाः भवन्ति न तु ज्ञानार्जनाय, सर्जनात्मकशक्तिः लुप्ता भवेत्, प्राप्ताङ्कयोग्यतापूर्वकं न भवेयुः, अङ्कप्राप्त्यर्थं कण्ठस्थीकरणाय एवं प्रोत्साहः प्रदीयते। पश्यन्तु, अङ्कप्राप्तिनिमित्तं कण्ठस्थीकरणं कुत्र चलेत्, निबन्धपरीक्षायां। निबन्धपरीक्षामध्ये सर्वं रटनं कृत्वा गच्छन्ति एव छात्राः।
पुनश्च वस्तुनिष्ठपरीक्षा मध्ये यद् अङ्कः प्राप्तिः तदपि किं भवति विश्वासयोग्य भवति एव। छात्राः परीक्षार्थं सन्नद्धाः भवन्ति, न तु ज्ञानार्जनाय। एतत्तु कुत्र भवति एव प्रचलति, अस्माकं निबन्धपरीक्षायां चलति एव। अतः सम्यक् उत्तरं किं भवति, यदि सर्वे प्रश्नाः वस्तुनिष्ठप्रश्नाः भवन्ति तर्हि अस्माकं सर्जनशक्तिः किं भवति, लुप्ता भवति। यत्र रचनात्मककौशलस्य वृद्धिः एव न भवति। स तत्र केवलमेव यत् विकल्पः अस्ति तदेव चयनं करोति, अतः छात्रस्य लेखनकौशलस्य वृद्धिः न भवति। अतः सम्यक् विकल्पः ऑप्शन बी भवति। अन्तिमं प्रश्नं पश्यन्तु। शिक्षणस्य केन्द्रबिन्दुः अस्ति। अयं प्रश्नः अपि ऐषमः आसीत् एव परीक्षायाम्। उद्देश्यं, महत्त्वं, पाठ्यपुस्तकं, पाठ्यक्रमः। सम्यक् विकल्पः अत्र किं भवति, भवन्तः वक्तुं शक्नुवन्ति एव। शिक्षणस्य केन्द्रबिन्दुः भवति पाठ्यपुस्तकम् इति। अयं प्रश्नः आसीत् एव CST 22 मध्ये आसीत् एव। शिक्षणस्य केन्द्रबिन्दुः किम् अस्ति इत्युक्ते पाठ्यपुस्तकं भवति शिक्षणस्य केन्द्रबिन्दुः। मित्राणि, एतदेव अद्यतन अस्माकं काश्चन प्रश्नाः आसन्। यान् प्रश्नान् वयम् अत्र सम्यक् रूपेण आलोचनां कृतवन्तः। पुनः अग्रिमसत्रे मिलामः। तावत्पर्यन्तं विरमामि। जयतु भारतं, वतु संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि, नमस्कारः, शुभरात्रि।